श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयो अयं पुरुषो यो यच्छ्रद्धः स एव स यजन्ते सात्विका देवान् यक्षरक्षांसि राजसा प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जना। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जना दम्भाहङ्कारसंयुक्ता कामरागबलान्विता कर्षयन्तः शरीरस्थं भूतग्राममचेतस मां चैवान्तशरीरस्थं तान् विद्यासुरनिश्चयान्। आहारसत्त्वपि सर्वस्य त्रिविधो भवति प्रिय यज्ञस्तपस्तथा दानं तेषां वेदमिमं शृणु। आयुसत्त्वबलारोग्य सुखप्रीतिविवर्धना रस्या स्निग्धा स्थिरा हर्दा आहाराः सात्विका प्रिया कट्वं लवणात्युष्ण तीक्ष्णरुक्षविदाहिनः आहारा राजसश्रेष्ठा दुःखशोकामयप्रदाः यातयामं गतरसं पूति पर्युषितं च यत् उच्छिष्टमपि च मेद्यं भोजनं तामसप्रियम् अफलाकाङ्क्षीभिर्यज्ञो विधिदृष्टो य युज्यते द्रष्टव्यवेति मनः समाधाय स सात्विक अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। विधिहीनमष्टानं मन्त्रहीनं दक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तपोच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाणम्यं तपोच्यते मनः प्रसाद सौम्यत्वं मौनमात्मविनिग्रह भावसंशुद्धिरित्येतत् तपोमानसमुच्यते। श्रद्धया पर्यातप्तं तपस्तत्त्रिविधं नरे अफलाकाङ्क्षीभिर्युक्तेः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत् पीडिया क्रियते तप परस्योत्साधनार्थं वा तत् तामसमुदाहतं दातव्यमिति यद्ध्यानं दीयते नोपकारिणे देशे काले च पात्रे च तद्ध्यानं सात्विकं स्मृतं प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिकीलिष्टं तद्ध्यानं राजसं स्मृतम्। अदेशकाले यद्ध्यानं पात्रेभ्यस्तु दीयते असतकृतमज्ञातं तत् तामसमुदाहतं। ओं तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृत ब्रह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादोमित्युदाहत्य यज्ञदानतपक्रिया प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपक्रिया दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सत्शब्दपाठ युज्यते यज्ञे तपसि दाने च स्थिति सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते असद्दया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पाठ न च तत्प्रत्यनो इह न च तत्प्रत्यनो हि ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओं तत्सत्।